नमस्सर्वेभ्यः सुसायं च। अद्य अस्यां कक्षायां तत्पुरुषसमासं पठामः। तस्य पुरुषः तत्पुरुषः अथवा सः पुरुषः तत्पुरुषः प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः भवति। अर्थात् तत्पुरुषसमासे प्रायः अन्तिमपदं प्रधानं भवति। तथा च समस्तपदस्य विभक्तिः, लिङ्गः, वचनं च विग्रहपदयोः अन्तिमपदस्य सदृशः भवति। यथा राज्ञः पुरुषः, राजपुरुषः। अत्र राज्ञः इत्यत्र राजन् शब्दस्य षष्ठी विभक्ति एकवचनरूपम् अस्ति। पुरुषः पुरुषशब्दस्य प्रथमा विभक्ति एकवचनरूपम् अस्ति। समस्तपदमपि राजपुरुषः प्रथमा विभक्ति एकवचनरूपम् अस्ति। पुरुषः इव, द्वितीयपदमिव, अन्तिमपदमिव, तदेव उक्तम्। पुनः तत्पुरुषस्य अष्टौ भेदाः भवन्ति। तद्यथा तत्पुरुषो अष्टविधो भूत् प्रथमादिविभक्ति नञ्कृतैर्भेदैः उत्तरपदजनितार्थो मुख्यस्तत्रेदि पण्डितैः ख्यातः। अर्थात् तत्पुरुषः प्रथमादिविभक्ति नञ्कृतैः भेदैः अष्टविधः अभूत्। तत्र उत्तरपदजनितार्थः मुख्यः इति पण्डितैः ख्यातः प्रसिद्धः इत्यर्थः। प्रथमा तत्पुरुषः यथा उत्तरकायः, उत्तरः कायः, उत्तरकायः। एकेन श्लोकेन स्मरामः। अमृतं यो पिबत् दैत्यः तं वैकुण्ठो द्विधा छिनत् राहुरुत्तरकायोऽस्य पूर्वकायो भवध्वजः। द्वितीया तत्पुरुषः। तत्र सूत्रमस्ति द्वितीया श्रुत अतीत पतित गत अत्यस्त प्राप्तापन्नैः। उदाहरणानि यथा कृष्णं श्रुतः, कृष्णश्रुतः। अत्र किमस्ति? कृष्णम् इति कृष्णशब्दस्य द्वितीया विभक्ति एकवचनरूपमस्ति। कृष्णं श्रुतः इति विग्रहपदयोः समस्तपदं किं भवति? कृष्णश्रुतः। अत्र कृष्ण इति प्रातिपदिकमेव अवशिष्यते। कृष्णम् इत्यस्य अम् इति विभक्तिप्रत्ययस्य लोपः भवति। लोपः भूत्वा किं भवति? कृष्णश्रुतः, कृष्णश्रुतः इति समस्तपदं भवति। एवमेव दुःखम् अतीतः, दुःखातीतः। प्रलयं गतः, प्रलयगतः। अत्र दुःखातीतः कथम् अभवत्? दुःखम् इत्यस्य अम् इत्यस्य लोपः भवति। तर्हि दुःख खकारस्य अनन्तरम् अकारः अस्ति। अतीतः इत्यत्रापि अकारः अस्ति। अकः सवर्णे दीर्घः इति सूत्रेण अकार अकारयोः ह्रस्व अकारद्वयं मिलित्वा दीर्घाकारः भवति। एवं दुःखातीतः। प्रलयं गतः। तत्र प्रलय गतः, प्रलयगतः। जीवनं प्राप्तः, जीवनप्राप्तः। तत्र वार्तिकमपि अस्ति। गम्यादीनाम् उपसङ्ख्यानम्। उदाहरणे यथा ग्रामं गमी, ग्रामगमी। अन्नं बुभुक्षुः, अन्नबुभुक्षुः।
तत्र स्मरणार्थं श्लोकः अस्ति। दुःखातीतो भवत्येव यदि कृष्णश्रुतो जनः अपि चान्न बुभुक्षुः सन् मुहूर्तसुखमश्नुते। तृतीया तत्पुरुषः। तत्र सूत्रत्रयमस्ति। प्रथमसूत्रमस्ति तृतीया तत्कृतार्थेन गुणवचनेन। उदाहरणानि यथा शङ्कुलया खण्डः, शङ्कुलाखण्डः। धान्येन अर्थः, धान्यार्थः। द्वितीयसूत्रमस्ति पूर्वसदृश सम ऊनार्थ कलह निपुण मिश्र श्लेक्ष्णैः। उदाहरणानि यथा मासेन पूर्वः, मासपूर्वः। मात्रासदृशः, मातृसदृशः। अत्र मातृ किमर्थं? मातृ एव ऋकारान्त प्रातिपदिकशब्दः मातृ इत्यस्ति, अतः मातृसदृशः। पित्रा समः, पितृसदृशः। पित्रासदृशः, पित्रा समः, पितृसमः। पित्रासदृशः, पितृसदृशः। मात्रासमः, मातृसमः। माशेन ऊनं, माशोनम्। अत्र ऊनार्थ इत्यपि अस्ति, अतः ऊनार्थे माशेन विकलं, माशविकलम्। वाचाकलहः। वाक्शब्दस्य तृतीयाविभक्ति एकवचनरूपमस्ति वाचा। वाचाकलहः, वाक्कलहः समस्तपदम्। आचारेण निपुणः, आचारनिपुणः। गुडेन मिश्रः, गुडमिश्रः। आचारेण श्लेक्ष्णः, आचारश्लेक्ष्णः। तृतीयसूत्रमस्ति कर्तृकरणे कृता बहुलम्। यथा हरिणा त्रातः, हरित्रातः। नखैः भिन्नः, नखभिन्नः। अत्र पश्यतु नखैः, तत्र विग्रहवाक्ये नखैः इति प्रथमपदे बहुवचनरूपमस्ति चेदपि द्वितीयपदम् एकवचने अस्ति भिन्नः इति कारणेन समस्तपदमपि एकवचने एव अस्ति, नखभिन्नः इति समस्तपदम्। तत्र वार्तिकमस्ति अवरस्योपसङ्ख्यानम्। अस्य उदाहरणं यथा मासेन अवरः, मासावरः, मासावरः। तत्र श्लोकः अस्ति मासावरः त्वं खलु मासपूर्वः त्वहं तु विद्यानिपुणो नितान्तम् इतीव संसद्यपि वाडवानां परस्परं वाक्कलहो बभूव। अत्र किं किमस्ति? मासावरः, मासपूर्वः, विद्यानिपुणः, वाक्कलहः चेति पदानि अस्मिन् श्लोके वर्तन्ते। चतुर्थी तत्पुरुषः। तत्र सूत्रमस्ति चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः। उदाहरणानि यथा यूपाय दारु, यूपदारु। भूताय बलिः, भूतबलिः। राष्ट्राय हितं, राष्ट्रहितं। भूताय हितं, भूतहितं। गवे हितं, गोहितं। गवे सुखं, गोसुखं। गवे रक्षितं, गोरक्षितं। धनाय लोभः, धनलोभः। ज्ञानाय तपः, ज्ञानतपः। तत्र वार्तिकमपि अस्ति अर्थेन नित्यसमासो विशेष्यलिङ्गता चेति वक्तव्यम्। उदाहरणानि यथा द्विजाय अयं,
द्विजार्थः अर्थात् सूपः पुल्लिङ्गे अस्ति। द्विजाय इयं द्विजार्था अर्थात् यवागुः स्त्रीलिङ्गे अस्ति। द्विजाय इदं द्विजार्थम् अर्थात् पयः नपुंसकलिङ्गे अस्ति। तत्र श्लोकः वर्तते गृहीभूतबलिं दत्ते गोसुखं तु कृषीबलः दत्ते यष्टायूपदारु कुण्डलाष्टापदं बुधः। पञ्चमी तत्पुरुषः। तत्र सूत्रत्रयमस्ति। प्रथमसूत्रं भवति पञ्चमी भयेन। उदाहरणमस्ति चोरात् भयं चोरभयं। द्वितीयसूत्रमस्ति अपेत अपोढ मुक्त पतित अपत्रस्तैरल्पशः। उदाहरणानि सन्ति सुखात् अपेतः सुखापेतः कल्पनायाः अपोढः कल्पनापोढः चक्रेण मुक्तः चक्रमुक्तः रोगात् मुक्तः रोगमुक्तः स्वर्गात् पतितः स्वर्गपतितः तरङ्गात् अपत्रस्तः तरङ्गापत्रस्तः ग्रामात् आगतः ग्रामागतः धर्मात् भ्रष्टः धर्मभ्रष्टः। तृतीयसूत्रमस्ति स्तोगान्तिकदूरार्थकृच्छ्राणि क्तेन। उदाहरणानि यथा स्तोगात् मुक्तः स्तोगान् मुक्तः अल्पात् मुक्तः अल्पान् मुक्तः अन्तिकात् आगतः अन्तिकादागतः अभ्यासात् आगतः अभ्यासादागतः दूरात् आगतः दूरादागतः विप्रकृष्टात् आगतः विप्रकृष्टादागतः कृच्छ्रात् आगतः कृच्छ्रादागतः। अत्र किमर्थं रूपाणि स्तोगमुक्तः अल्पमुक्तः अन्तिकागतः अभ्यासागतः दूरागतः विप्रकृष्टागतः कृच्छ्रागतः इति न सन्ति? अत्र विभक्तिप्रत्ययस्य लोपः किमर्थं न जातः इति चेत् पञ्चम्याः स्तोगादिभ्यः इति सूत्रेण विभक्तिप्रत्ययानां लोपः अत्र न जातः इति स्मरणीयम्। पञ्चमी तत्पुरुषस्य एकं वार्तिकमस्ति भयभीत भीति भीरिति वाच्यम्। उदाहरणानि यथा मृगात् भीतः मृगभीतः मृगात् भीतिः मृगभीतिः मृगात् भीः मृगभीः। अत्र श्लोकः वर्तते पूर्वं चोरभयं प्राप्य व्याघ्रभीतः ततः परं सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम्। षष्ठी तत्पुरुषः। तत्र सूत्रद्वयं वर्तते। तत्रापि प्रथमसूत्रमस्ति षष्ठी केवलं षष्ठी। उदाहरणानि सन्ति राज्ञः पुरुषः राजपुरुषः देवस्य पूजा देवपूजा सुखस्य भोगः सुखभोगः गवां शाला गोशाला। द्वितीयसूत्रमस्ति याजकादिभिश्च। उदाहरणे यथा ब्राह्मणस्य याजकः ब्राह्मणयाजकः देवस्य पूजकः देवपूजकः। तत्र वार्तिकद्वयमस्ति। तयोः प्रथमवार्तिकं वर्तते गुणात्तरेण तरलोपश्चेदि वक्तव्यम्। यथा
सर्वेषां श्वेततरः सर्वश्वेतः सर्वेषां महत्तरः सर्वमहान् तत्र प्रथमा विभक्ति रूपमेव भवति समस्तपदे द्वितीयवार्तिकमस्ति कृद्योगाच्च षष्ठी समस्यत इति वाच्यम् उदाहरणमस्ति इक्ष्मस्य वृश्चनः इक्ष्मवृश्चनः तत्र श्लोकः भवति वृक्षमूलमुपाश्रित्य जपतो देवपूजकात् अधिगं राजपुरुषः सेव्यः सर्वमहान्यतः सप्तमी तत्पुरुषः तत्र बहूनि सूत्राणि वर्तन्ते सूत्रद्वयं वक्ष्यामि प्रथमसूत्रं भवति सप्तमी शौण्डैः उदाहरणे यथा अक्षेषु शौण्डः अक्षशौण्डः ईश्वरे अधीनः ईश्वराधीनः दाने श्रेष्ठः दानश्रेष्ठः धर्मे मतिः धर्ममतिः मतिः इत्युक्ते बुद्धिः कार्ये कुशलः कार्यकुशलः शास्त्रे प्रवीणः शास्त्रप्रवीणः द्वितीयसूत्रं भवति सिद्धशुष्कपक्वबन्धैश्च उदाहरणानि सन्ति साङ्गास्ये सिद्धः साङ्गास्यसिद्धः आदपे शुष्कः आदपशुष्कः स्थाल्यां पक्वः स्थालीपक्वः चक्रे बन्धः चक्रबन्धः अत्रापि श्लोकः वर्तते प्राश्यान्यम् ईश्वराधीनं स्थालीपक्वं तु मानवः वर्तमनि आतपशुष्कः सन् दानसौण्डः कथं भवेत् इति सूत्रमस्ति नञ्यतत्पुरुषः अस्ति कर्मधारयः अस्ति द्विगुसमासः अस्ति तत्सर्वम् अग्रिमदिने पठामः धन्यवादः।